श्रीगणेशाय नमः। ॐ सुरासुरगणैः सेव्यां सिद्धविद्याधरे सदा वन्दे सूरसुतां दुर्गां त्रिनेत्रां शूलधारिणीम्। ॐ श्रीदुर्गायै नमः। द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णीकछन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं महालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम्। ॐ अक्षस्त्रकपरशुङ्गदेषु कूलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशुदर्शने च दधति हस्ते प्रसन्नाननं सेवे सैरीभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषि उवाच देवासुरमभूद्युधं पूर्णशब्दशतं पुरा महिषे सुरानामधीपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्ये देवसैन्यं पराजितं जित्वा च सकलान् देवान् निन्दोऽभून्महिषासुरः पुरस्कृत्य गतास्तत्र यत्रे गरुडध्वजो यथावृत्तं तयोस्तत्त्वं महिषासुरचेष्टितं त्रिदशाः कथायाम सुरदेवाभिवस्तितरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारणं स स्वयमेवाधिष्ठितिति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नः स्म वधस्तस्य विचिन्तताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रूकुटीकुटिलाननो ततोऽतिकोपपूर्णस्य चक्रिणो वदनान्ततः निश्चक्रामहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तचैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभुन्नारी व्याप्तलोकत्रयं त्विषा यदभुच्चाद्भवं तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा स्तम्भेन स्तनयो युग्मं मध्यं चेन्द्रन चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदद्गुल्योऽर्कतेजसा
वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तः सम्भुतः प्रजापतेन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोत्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवत्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापु अमरा महिषादिताः शूलं शूलाद्विनिष्पृत्य ददौ तत्सेऽपि नाकधृक् चक्रं च तद्वानकृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तत्सेहुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलीशादमराधिपः ददौ तत्से सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमलकुण्डलं समस्तरोमकुशेषु निजरश्मिनदिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वद ग्रेवेयाकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तत्से परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजं मालां शिरस्यूरसि चापराम् अदज्जलधिः तत्से पङ्कजं च तिशोभनम् हिमवानवाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सूरया पानपात्रं दधाधिपः शेषः च सर्वनागेशः महामणिविभूषितं नागहारं ददौ तत्से दत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्ततः सन्मानिताननादोश्चैः साट्टहासं मुहुर्मुहुः तत्स्यानादेन घोरेण कृत्सन्यमापुरीतं नभः अमयतातिमहता प्रतिशब्दः महाभूत चुक्षुः सकलालोकः समुद्राः च कम्पिरे चचला वसुधा चेलुः सकलाश्च महिधारः जयेति देवाश्च मुदा तामुचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्टवां समस्तं संक्षुब्धं त्रैलोक्यममरायः सन्नत्वाखिलाः सैन्यास्ते समुस्तस्तुरुदायुधः आह किमेतदिति क्रोधा दाभाष महिषासुरः अभ्यधावतः तं शब्दं
अशेषः असुरः वृतः सह ददर्श ततः देवीं व्याप्तलोकत्रयां त्विषा पादात्क्रान्त्या नतभुवं किरीटः उल्लिखितम्बरान् शोभितशेषपातालां ध्वनुः चान्निः स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्ते राधिपीतदिगन्तरं महिषासुरसेनानिः चिक्षुराख्या महासुरः युयुधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः उदग्राख्या महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः 50 च नियुतेः असिलोमा महासुरः अयुतानां शतेः षड्भिः बाष्कलो ययुधे रणे गजवाजी सहस्रौधेः अनेकः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पश्चर्षदभिरथायुतेः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुषतो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्निपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपटिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्थानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्णिनी अनायस्थानना देवी स्तूयमाना सुरर्षिभिः मुमुचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्वीन हुताशनः निःश्वासनमुमुचेयाच युध्यमानारनेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुः ते परशुभिः भिन्निपालसी पट्टिशैः नाशयत्नोऽसुरागणान् देवी शक्त्युपबृंहितः अवादयन्त पटहान गणाः शखांस्तथा परे मृदगंश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदाशक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन् विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णौ खड्गपातेस्तथा परे विपोथितानि पातेन गदया भुवि शेतरे
वेमुश्च केचिद्रुधिरं मूलसेन शुभं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरः शरौघेन कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणन् मुमुचुस्त्रिदशार्दनः केषाञ्चित् बहवः छिन्नः छिन्नग्रीवः तथा परे शिरांसि पेतुरशेषा मन्ये मध्ये विदारितः विच्छिन्नजङ्घस्तत्परे पेतुर्हुर्व्या महासुरः एकबाह्यक्षिचरणः केविदेव्या द्विधा कृतः छिन्नेऽपि चान्ये शिरसि पतितः पुनरुत्थितः कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः दन्द्रुतुः च अपरे तत्र युद्धे तुर्यलयभाश्रित कबन्धः छिन्नशिरसः खड्गशत्रुष्टिपाननय तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातिते रथनागाश्वः असुरः च वसुन्धरा अगम्य सा भवत्तत्र यत्र भृत्सः महारणः शोणितोघा महानद्यः सद्यः तत्र प्रसुश्रुवुः मध्ये च सुरसैन्यस्य वारणसूरवाजिनाम शनेन तत् महासैन्यम् असुराणां तथाम्बिका निन्ने क्षयं यथा वह्निं स्तृणदारु महाचयनं सह च सिंहमहानादम् उत्सृजद्धुतकेसरः शरीरेभ्यः अमरारिणाम् असुनैव वचिन्वती देव्यगणैश्च ते तस्त्र कृतं युद्धं महासुरेः यथेषां तुतुषुर्देवः पुष्पवृष्टिमुचः विद इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधः नाम द्वितीयः अध्यायः। श्रीदुर्गेय नमः। तृतीयोऽध्यायः। ॐ उदतभानुसहस्रकान्तिम् अरुणक्षौमां शिरोमालिकां रक्तलिप्तपयोधारां जपवटी विद्यामभितिं वरं हस्ताब्जे दधति त्रिनेत्र विसलद्रक्तारविन्द्रश्रियं देवीं बद्धहिमांशुरत्न मुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषि उवाच निहन्यमानं तस्मैन्यमवलोक्य महासुरः सेनानीश्चिशुरः कोपा ययो योद्धुमथाम्बिकां स देवी शरवर्णेन ववर्न समरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्णेन तोयदः तस्य छित्त्वा ततः देवी लीलया एव शरोत्कारं जघानतुरगानबाणैः यन्तारं च एव वाजिनां विच्छेद च धनुः सद्यः ध्वजं च अतिसमुच्छ्रितं विव्याध च एव गात्रेषु भिन्नधन्वानमाशुगेः सह छिन्नछन्वा विरथः हताश्वो हतसारिथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघाण भुजे सव्ये देवीमप्यतिवेगवान् तत्स्या खड्गभुजं प्राप्य पपालनृपनन्दन ततो जग्राह शूलं सह
कोपातरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यं महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बम् इव अम्बरात् दृष्ट्वा तत् आपत्शूलं देवी शूलम् अमुच्यत तत् शूलं शतधातेन नीतं सह च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतो आजगाम गजारूढः चामरः स्त्रीदशार्दनः सः अपि शक्तिं मुमोच अथ देव्यः तातम्बिका धृतम् हुङ्कारभिहतं भूमौ पातयामास निष्प्रभात् भग्रां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणेस्तपि साचितं ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधेन तेनोश्चे त्रिदशारिणा युध्यमानः ततः तौ तु तस्मात् नागतमहिं गतो युयुधाते अतिसंरब्धौ प्रहारः अतिदारुणः ततः वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरः च चामरस्य पृथक् कृतम् उद्ग्रह च रणे देव्या शिलावृक्षादिभिः हतः दन्तुमुष्टितले च एव करालः च निपातितः देवी क्रुद्धा गता पाते चूर्णयामास च उद्धतं बाष्कलं भिन्निपालेन बाणे ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायत् पातयामास वै शिरः दुर्धरं दुर्मुखं चौभौ शरैर्निर्णेयमक्षयम् एवं संशीयमाने तु स्वसैन्यमहिषासुरः महिषेन स्वरूपेण त्रासयामास तान् गणान् काञ्चित् तूष्णप्रहारेण पूरक्षेपः तथा परान् लाङ्गुलत्ताडिताश्चन्य शृङ्गाभ्यां च विदारितात् वेगेन काञ्चिदपारन् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रथमाणिकम् अभ्यधावत सहसुर सिंहं हन्तु महादेव्यः कोपं चक्रे ततःम्बिका सः अपि कोपात् महावीर्यः कूरक्षुन्नमहीतलः शृङ्गाभ्यां पर्वतानुच्चान् चिक्षेप च ननाद च वेगभ्रमणवीक्षुन्ना महीतस्य व्यशीर्यत लाङ्गुलेनाहतश्चब्धिः प्लावयामास सर्वतः खण्डं खण्डं युयुर्घनः श्वासनिलस्तः शतशः निपेतुः नभसः जलः इति क्रोधसमाध्यातम् आपतत्मं महासुरं दृष्ट्वा सा चण्डिका कोपं ततवधाय तदाकरोत् साक्षित्वा तस्य वेपाशं तं बबन्ध महासुरं तत्याज महिषं रूपं सः अपि बुद्धः महामृधे ततः सिंहो भवत्यद्यो यावत्स्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिः अदृशत तत एवाशु पुरुषं
देवी चिच्छेदसायकेः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतः तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो महिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः कृत्वा जगन्माता चण्डिकापानमुत्तमं पापो पुनः पुनश्चैव जहासारुणलोचना ननर्दचारुसहसोऽपि बलवीर्यमदौद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधराम सा च तान् प्रहीतान्तेन चूर्णयन्ती शरोत्करे उवाच तं मदोद्धूत मुखारागाकुलाक्षरं गर्ज गर्ज क्षणं मूढ मधुयावप्तिपाम्यहं माया त्वयि हतेत्रैव गर्जिष्यन्त्याशु देवतः एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनेनमताडयम् ततः सः पीपदाक्रान्तः तया निजमुखात् ततः अर्धनिष्क्रान्तः एव दिव्यवीर्येण संवृतः अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणः तुष्टुवुः तां सुराः देवीं सह दिव्यैः महर्षिभिः जुगुहुर्गन्धर्वपतयो न नृतुश्चाप्सरोगणः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवरदः नाम तृतीयः अध्यायः। ॐ श्रीदुर्गायै नमः। चतुर्थोऽध्यायः। ध्यानम्। ॐ कालाभ्राभ्यां कटाक्षहरिकुभयदां मौली बद्ध इन्दुः रेखां शङ्खं चक्रं कृपाणं त्रिशिखम् अपि करेः उद्वहन्ति त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। ॐ ऋषि उवाच शक्र आदयः सुरगणाः निहते अतिवीर्ये तस्मिन् दुरात्मनि सुरा हरिबले च देव्या तां तुष्टुवुः प्रणतिनम्र शिरोधरां सह वाग्भिः प्रहर्ष पुलक उद्गमचारुदेहाः देव्या यया इतत इदं जगद आत्मशक्त्या निशेन देवगणशक्तिसमूहमूर्त्या ताताम्बिकाखिलदेव महर्षिपूज्यां भक्त्वा नताः स्म विदधातु शुभानि सानः यस्या प्रभावतं तुलं भगवानन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च अशुभभस्य मतिं करोतु या श्रीः स्वयं सकृतीनां वनेषु अलक्ष्मीः
पाप आत्मनां कृति धियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नमः स्म परिपालय देवी विश्वं किं वर्णयां तव रूपम् अचिन्त्यमेतत् किं च तीवीर्यम् असुरक्षयकारी भुरि किं च आहवेषु चरितानि तव अद्भुतानि सर्वेषु देवी असुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुण अपि दोषे न ज्ञानसे हरिहर अदिभिः अपि अपारा सर्वाश्रयखिलमिदं जगत अंशभूतम् अव्याकृता हि परमा प्रकृतिः त्वम् आद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुः आश्चार्यसे त्वं मतः एव जैन्यः स्वधा च या मुक्तिहेतुः अविचिन्त्यः महावक्रत्वम् अभ्यस्यसे सुनियत इन्द्रियतत्त्वसारेः मोक्ष अर्थिभिः मुनिभिः अस्तसमस्तदोषैः विद्या असि सा भगवती परमा हि देवी शब्दात्मिका सुमिलं त्रिकयजूषां निधानम् उद्गीतरम्यपदपाठवतां च सां नाम देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासी देवी विदित अखिलशास्त्रसारा दुर्गासी दुर्गभवसागरनौः संगा श्रीकैटभरी हृदयहतकृतधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशतसहासम अमलं परिपूर्णचन्द्र बिम्बाणुकारी कवन उत्तमकान्तिकान्तम् अति अद्भुतं प्रहतम् आत्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकरालम् उद्यत्तशशाङ्कसदृशः छवीयतन सद्यः प्राणान्मुमोच महिषः तत्अतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विद्यातमेतधुनैव यदस्तमेत नितम्बलं सुविपुलं महिषासुरस्य ते समस्ता जनपदेषु धनानि तेषां यशांसि न च सिदति धर्मवर्गः धन्यास्थ एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवी सकलानि सदैव कर्म न्यत्यादृतः प्रतिदिनं सकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवी तेन दुर्गे स्मृता हरिषि भीतिमशेषजन्तोः स्वस्तेः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखः भयहारिणी का त्वदन्या सर्वोपकारकरणाय सदादरचित्ता एभिर्हतेर्जगदुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नृणमहितान् विनिहंसि देवी दृष्टवैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्र हिनोषि शस्त्रं लोकान् प्रयान्तु रिपवःपि शस्त्रपूता इत्वं मतिर्भवति तेष्वपि ते अतिसाध्वी
खड्गप्रभाणिकरविस्फुरन्ने तथा उग्रे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यत्नगाता विलयम् अंशुतम् इन्दुखण्ड यन्नागता विलयमम् अंशुमत् इन्दुखण्ड योग्यानन्तव विलोकयतां तदेतन् दुर्वृत्तवृत्तशमनं तव देवी शीलं रूपं तं तथा एतेतचिन्तम् अतुलं मनेः वीर्यं च हन्तृरुतदेव पराक्रमाणां वैरीष्वपि प्रकटितैव दया त्वयेतं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारी कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वयैव देवी वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धति तेऽपि हत्वा निताः दिवं रिपुगणाः भयमपि अपास्तकम् अस्माकम् उन्मदसुरारी भवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापच्छानिः स्वनेन च प्राप्यां रक्ष प्रतीच्छां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां यथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मान् तथा भुवं खड्गशूलगदादीनि यानि चात्रीनि तेऽम्बिके करपल्लवसङ्गिनी तेः अस्मान् रक्ष सर्वतः ऋषि उवाच एवं तु तासुरैर्दिव्यैः कुसुमैः नन्दनोद्भवे अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः त्रिदशैः दिव्यैः धूपैः तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरन् व्रीयतां त्रिदशः सर्वे यत् अस्मतः भिवाञ्छितं भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यत अयं निहतः शत्रुः अस्माकं महिषः असुरः यदि चापि वरो देवत् स्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेथः परमापदः यच्च मत्रे सवेभिः त्वां सोष्याति अमलानने तस्य वित्तऋषिः विभवे धनदारादिसम्पदां वृद्धये स्मतप्रसन्ना त्वं भवेतः सर्वदाम्बिके ऋषि उवाच इति प्रसादिता देवेः जगतः अर्थे तथात्मनः तथेयुक्त्वा भद्रकाली बभुवान्महीर्तनृपः इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यः जगत्त्रयहितैषिणी पुनः च गौरीदेहात् सा सम्भूता यथा भवत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ॐ ह्रीं इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुरोऽध्यायः।